हरिः ओम नमो नमः नर्मदाष्टकम् तस्य च चतुर्थः श्लोकः श्लोकः एवं वर्तते गतं तदैव मे भयं त्वदम्बु वीक्षितं यदा गतं तदैव मे भयं त्वदम्बु वीक्षितं यदा मृकुण्डु सूनु शौनकासुरारि सेवि सर्वदा मृकुण्डु सूनु शौनकासुरारि सेवि सर्वदा पुनर्भवाब्धि जन्मजं भवाब्धि दुःख वर्मदे पुनर्भवाब्धि जन्मजं भवाब्धि दुःख वर्मदे त्वदीय पाद पंकजं नमामि देवि नर्मदे त्वदीय पाद पंकजं नमामि देवि नर्मदे हे मातः अहम् तव चरणकमलं प्रणमामि पूज्यः आदिशंकराचार्यः अस्मिन् श्लोके केवलं नर्मदा दर्शनमात्रेण किं फलम् इति प्रथमे एव चरणे अस्मान् बोधयति यत् त्वद् अम्बु वीक्षितं तस्मिन्नेव क्षणे सत्यं सदा सर्वदा मानवस्य जीवने एकः भयः आहार निद्रा भय मैथुनं च तत्र भयस्य प्राधान्यं यतो हि मानवः न अपितु एतत् चतुष्टयं सामान्यमेतत् पशुभिर्नराणाम् अर्थात् सर्वेषां जीवानां तत्र भयस्य अनुभूतिः यदि न चेत् बहुविधः भयः किन्तु मरणस्य भयः तु अस्ति एव किन्तु हे मातः त्वद् अम्बु यदा वीक्षितं तव जलं तदा त्वज्जलं सदा सर्वदा यद् भयस्य भव मरणस्य यद् भयं तत्तु सदा सर्वदा गतं यतो हि गतं तदैव मे भयं त्वदम्बु वीक्षितं यदा त्वद् अम्बु यदा वीक्षितं तत्क्षणमेव मे भयं गतम् अरे भगवती हे मातः भवती कीदृशी वर्तते वर्तसे वा तर्हि पुनर्भवाब्धि जन्मजं भवाब्धि दुःख वर्मद अत्र मानवस्य जीवने एव न अपि तु जीवानां यथा कर्माणि तदनुरूपं पुनः जन्म प्राप्नोति अत एव तु कथितं पुनरपि जननं पुनरपि मरणं
पुनरपि जननी जठरे शयनम्। पुनः पुनः एषः क्रमः। किंतु हे नर्मदे, त्वं तु अस्मिन् विषये वर्मदा असि, अतः वर्मदे भवाब्धि दुःख वर्मदे। भव इत्युक्ते संसारः, संसारस्य यद् दुःखं तस्मिन् दुःखे अथवा तस्मात् अथवा तेभ्यः दुःखेभ्यः त्वं रक्षणं, कवचं रक्षणं, कवचरूपं रक्षणं तत्त्वं ददासि, अतः वर्मदे। न केवलम् एतदेव, पुनर्भवाब्धि जन्म ज पुनर्जन्मरूपीयः अब्धि समुद्रः। तत्र अस्मिन् समुद्रे किम् अस्ति? जन्म मरणं, जन्म मरणम् इति पुनर्भवाब्धौ जन्म मरणात्मकं यत् चक्रं, दुःखात्मकं चक्रं, तस्मात् रक्षणं, रक्षणार्थं यत् कवचं, तत् कवचरूपं, कवचरूपात्वमसि, कवचमेव ददासि, त्वं वर्मदे। अतः हे भगवती, अहं त्वां प्रणमामि। इतोधिकं किं कथयामि? तर्हि मृकुण्डुसूनुशौनका सुरारि सेवि सर्वदा, सर्वदा सर्वथा तव, हे भगवती, मृकुण्डुसूनु अर्थात् मार्कण्डेयः, ततो शौनकः आदिभिः तथैव देवैः बहुवारं नैकवारं भवति पूजिता, अर्थात् देवैः ऋषिभिः मुनिभिः त्वं समर्चिता, सर्वदा समर्चिता एतादृशी हे भगवती, अहं तव चरणम् उत वा तव चरणपङ्कजं त्वदीयपादपङ्कजम् अहं नमामि, प्रणमामि। हे मातः, पुनः पुनः त्वामहं प्रणमामि, नमामि। गतं तदैव मे भयं त्वदम्बुवीक्षितं यदा मृकुण्डुसूनुशौनकासुरारिसेवि सर्वदा पुनर्भवब्धिजन्मजं भवब्धिदुःखवर्मदे त्वदीयपादपङ्कजं नमामि देवि नर्मदे, नमामि देवि नर्मदे, नमामि देवि नर्मदे।